अथ बगलामुखी स्तोत्रम्। श्री गणेशाय नमः। श्री बगलामुखी दिव्यै नमः। ओम अस्य श्री बगलामुखी स्तोत्रस्य भगवान नारद के बगलामुखी देवता मम सन्निहितानां दुष्टानां विरोधीनां वाङ्मुखपद जीवा बुद्धीनां स्तंभनार्थे श्री बगलामुखी पर प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम लिंग अंगुष्ठाभ्यां नमः। ओम बगलामुखी तर्जनीभ्यां स्वाहा। ओम सर्वदुष्टानां मध्यमाभ्यां बकट। ओम वाचं मुखं पदम स्तंभयानामिकाभ्यां हुम। ओम जिह्वां कीलय कनिष्ठिकाभ्यां बहुखट। ओम बुद्धिं नाशय। ओम ह्लीं स्वाहा करतल करपिष्टाभ्यां फट। एवं हृदयादि। अथ ध्यानम्। सौवर्णासन संस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभाङ्गर्चिं शशाङ्कमुकुटस्रक्चम्पकस्रग्युतां हस्तैर्मुद्गरपाशबद्धरसनां संबिभ्रतीं भूषणैर्व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्थिं चिन्तये। अथ मंत्र। ओम ह्लीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदम स्तंभय जिह्वां कीलय बुद्धिं नाशय ह्लीं ओम स्वाहा। अथ स्तोत्रम्। ओम मध्ये शुभादिमण्डप रत्नवेद्यां सिंहासनोपरिगतां परिपीतवर्णां पीताम्बराभरण माल्यविभूषिताङ्गीं देवीं भजां द्युत्मुद्गर्भैर्जिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं निपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराख्यां द्विजां भजामि। ओम चलत् कनक कुण्डलो लसित चारुगण्डस्थलीं लसत् कनक चम्पगद्युतिबिम्बाननां गदाहत विपक्षिकां कलितलोलजिह्वाञ्चलां स्मरामि बगलामुखीं विमुख वाङ्मुखस्तम्भिनीं प्यूको दधिमध्य चारु बिलसद्रोक्तोत्पले मण्डपे तत्सिंहासन मौलिपातितर्पुं प्रेतासनाद्यासनीं स्वर्णावां करपीडितारिरसनां ब्राह्म्यद्गदां बिभ्रति मित्तं दायाति यान्ति तस्य विलयं सद्योत्सर्वापदः। देवी त्वच्चरणाम्बुजार्चन कृते ज्यापीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च पुनर्मन्त्रं मनोज्ञाक्षरम्। पीठ ध्यान परोत कुंभक वशाद बीजं स्मृत पार्थिवीं तस्यामित्रमुखस्य वाचहृदये जाड्यां भवेत् तत्क्षणात्। वादी मूकतिरङ्कति क्षितिपतेर्वैश्वानरः शीतति क्रोधी सम्यग् दुर्जनः क्षिप्राणुगः खञ्जति। गर्भी खर्वत् सर्विजडत् त्वद्यन्त्रनायन्त्रितः श्रीनित्ये बगलामुखी प्रदिनं कल्याणि तुभ्यं नमः। मन्त्रश्चात्मबलं विपक्षदलने स्तोत्रं पवित्रं च ते जन्त्रं वादिनियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते। माता श्री बगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे तन्नामग्रहणेन संसद्मुखस्तम्भो भवेद्वादिनाम्। दुष्टस्तम्भनमुग्रवैरिशमनं दारिद्र्यविद्रावणं भूभृद्भीष्मणं चलन्मृगदिशां चेतः समाकर्षणं सौभाग्यैकनिकेतनं जमदिशः कारुण्यपूर्णामृतं मृत्यो मारणमाविरस्तु पुरतो मातस्त्वदीयं वपुः। मातर्भञ्जे मे विपक्षबध्नां जिद्वां च संकीलय ब्राह्मी मुद्रे मुद्रया सुधिष्णां मुग्रां गतिं स्तम्भय शत्रुशूर्णय देवी तीक्ष्ण गदया गौरांगी पीताम्बरे विघ्नौगं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे। मातर्भैरव भद्रकाल विजये वाराहि विश्वाश्रये श्री विद्ये समये महेश बगले कामाक्षि वामे रमे। मातंगी त्रिपुरे परात्परतरे स्वर्गापवर्गप्रदे दासोऽहं शरणागतः करुणया विश्वेश्वरि त्राहि माम्। शरणभे चौरसंगे प्रहण समये बंधने बारी मध्ये विद्यावादे विवादे प्रकृतिनिप्तौ दिव्य काले निशायां वस्वते स्तंभने वार्युवत् समये दुर्विवादे रणे वा गच्छन् तिष्ठन् त्रिकालं यदि पठत् शिवं प्रप्नयादासुधीरः। नित्यं स्तोत्रमिदं पवित्रमी यो देव्या पठद्याद्राद्युत्वा नत्र इदं तथैव समरे बाहु करे वा गले। राजानो पर्यो मदान्धकर्णः सर्पा मृगेन्द्रादिकास्ते वजान्ति विमोहिता रिपुगणा। लक्ष्मी स्थिरा सर्वतः त्वं विद्या परमा त्रिलोक जननी विघ्नौघ संचेदनी जोकाकर्कण कारणी जगतामानंद संवर्धनी दुष्टोच्चाटन कारणी जन्मनः सम्मोसन्दायिनी। जीवां कीलय भैरवी विजयते ब्राह्मीश्च विद्यापरा विद्यालक्ष्मी सर्वसौभाग्यमायु पुत्रै पौत्रै सर्वसाम्राज्य सिद्धि। मानं भोगो वश्यमारोग्य सौख्यं प्राप्ते तदद्भुतलेष्मिन्नरेण यत्कृतं जप्स्नां गदितं परमेश्वरी दुष्टानां निग्रहार्थाय तद्गृहीण नमस्तुते। ब्रह्मास्त्रमिति विख्यातं त्रिलोकेषु विश्रुतं गुरुभक्ताय दातव्यं नो देयं यस्य कश्चित्। पीताम्बरां च द्विजां त्रिनेत्रां गात्रकोज्ज्वलां शिलामुद्गरहस्तां च स्मृतां बगलामुखीम्। इति श्री बगलामुखी स्तोत्रं संपूर्णं। श्री श्री 108 बगलामुखी देव्यै नमः।